दशमस्कन्धः अथ पञ्चचत्वारिंशोऽध्यायः 45th chapter रागं कल्याणी। श्रीशुक उवाच पितरौ उपलब्धार्थौ विदित्वा पुरुषोत्तमः मा भूतिति निजा माया तथा न जनमोहिनी। उवाच पितरावेत्य साग्रजः सात्वदर्शवः कृष्णया वनतः प्रीणन् अम्बदातेति सादरम् तास्पत्तो युवयोः तात नित्य उत्कण्ठितयोरपि बाल्यपौकण्डकैशोराः पुत्राभ्याम् अभवन् क्वचित् न लब्धो दैवहतयोः वासो नो भवदन्तिके यां बाला पितृगेहस्ता इन्दन्ते लालितामृतं सर्वार्थसम्भवो देहगाजनितः पोषितो यतः तयोर्याति निर्देशं पित्रोर्मत्यः शतायुषा यास्तयोरात्मजकल्पात्मना च धनेन च वृत्तिं न दद्यातं प्रेत्य स्वमांसं खादयन्ति मातरमितरं वृद्धं भार्यां साध्वीं सुतं शिशुं गुरुं विप्रं प्रपन्नं च कल्पो अभिश्वश्रयन् मुदः तन्नावकल्पयो कंसात् नित्यम् उद्विग्नचेतसः मोगमेते व्यतिक्रान्ता दिवसा वामनर्चतोः तक्षन्तु मर्गतः तात मातर्नौ परतन्त्रयोः अकुर्वतोर्वां शुश्रूषां कृष्टयोः दुर्हृदा। श्रीशुक उवाच इति माया मनुष्यस्य हरेर्विश्वात्मनो गिरा मोहितावङ्कमारोप्य परिष्वज्या पतुर्मुदम् सिञ्चन्तौ अष्टुधाराभिः स्नेहपाशेन चावृतौ न किञ्चित् उच्चतो राजन् बाष्पकण्ठो विमोहितौ एवमाश्वास्य पितरौ भगवान् देवकीसुतः मातामहं तु उग्रसेनं यदूनामकरो नृपम् आगचास्मान् महाराज प्रजाख्याख्यप्तुमर्हसि ययादिशापाद्भिः नासितव्यं नृपासने महिभृत्य उपासीने भवतो विबुधादयः बलिन्मरन्त्यवनताः किमुदान्येन राधिकाः सर्वान् स्वाज्ञातिसम्बन्धान् दिव्यः कंसभयाकुलान् यदुवृष्टि अन्धकमधूदाशार्कपुरादिकान् सभाजितान् समाश्वास्य विदेशान् श्वासकर्षितान् यवासयत् स्वगेहेषु वित्तैः सन्दर्भ्य विष्पकत् कृष्णसङ्कर्षणभुजैः गुप्तालब्धमनोरथाः गृहेषु वेमिरे सिद्धाः कृष्णरामगतज्वराः वीक्षन्तो अहरः प्रीता मुकुन्दवदनाभुजम् नित्यं प्रमुदितं श्रीमते सदयस्मृतवीक्षिणम् तत्र प्रवेशोऽप्यासन्न युवानः अतिबलोजतः पिबन्तः क्षयमुकुन्दस्य मुखामुजसुधां अतनन्दं समासाद्य भगवान् देवकीसुतः सङ्कर्षणश्च राजेन्द्र परिष्वज्येदमोचतुः पितर्युवाभ्यां स्निग्धाभ्यां पोषितौ लालितौ वृषम् पित्रोऽभ्यधिका प्रीतिः आत्मजेषु आत्मनोभिः सपिता सा च जननीयौ पुष्टीतां सुपुत्रवत् शिशून् बन्धुभिरुत्सृष्टान् कल्पैः पोषरक्षणे यातयूयं मृजं तात वयं च स्नेहदुःखितान् ज्ञातीन् वो द्रष्टुमिष्यामः विधाय सुहृदान् सुखम् एवं सान्त्वय्य भगवानन्दं सम्प्रजमच्युतः वासः अलङ्कारकुट्याद्यैः अर्हयामास सादनम् इत्युक्तौ सोपरिष्वज्य नन्दः प्रणयोत्पलः पूरयन्नश्रुतर्नेत्रे सखकोपैर्वचम्ययो अधशूरसुतो राजन् पुत्रयोः समकारयत् पुरोदसा ब्राह्मणैश्च तावद्विष संस्तुतिम् देव्यो दक्षिणा गावो रूपमाला स्वलङ्कृताः स्वलङ्कृतेभ्यस्तं पूज्य सवत्साः क्षोममालिनेः या कृष्णरामजन्मक्षेमदो मनोदत्ता महामतिः ताश्च ददात् अनुस्मृत्य कंसेन अधर्मतो वृताः ततश्च लब्धसंस्कारो द्विषत्वो प्राप्य सुब्रतो गर्गाद्यत कुलाचार्यात् गायत्रं मृदमास्थितौ प्रभवौ सर्वविद्यानां सर्वज्ञो जगदीश्वरो सिद्धामलज्ञानं गुहमानौ नरेहितैः अतो गुरुकुले वासमिच्छन्तौ उपजग्मतुः काश्यं सान्दीपनिं नाम यवन्ती पुरवासिनम् यतोपसाद्यतौ दान्तौ गुरो वृत्तिमनिन्दिता ग्राहयन्तौ उपेतौ भवत्कक्त्या देवमिवाकृतौ तयोः द्विजवरस्तुष्टः शुद्धभावानुवृत्तिभिः प्रोवाच वेदान् अखिलान् साङ्गोपनिषदो गुरुः सरहस्यन्दनुर्वेदं धर्मान्यापदयां तथा च अन्वीक्षिकीं विद्यां राजनीतिं षड्विदां सर्वं नरवरश्रेष्ठो सर्वविद्या प्रवर्तको सकृन्निकरमात्रेण तौ सञ्जगृतरुनृप अहोरात्रिः चतुष्षष्ट्या संयत्तौ तावती कलाः गुरुदक्षिणया आचार्यं चन्दयामास तु नृप द्विजस्तयोस्तं महिमानमद्भुतं संलक्ष्य राजन् अतिमानुषीं मतिं सम्मन्त्रपत्न्या समहार्णवे मृतं बालं प्रभासे वरया बभूवः
तथेत्यदारुह्य महारथौ रथं प्रभासमासाद्य दुरन्त विक्रमो वेलाम्बभ्रज्य निशीदतु क्षणं सिन्धुर्विदित्वार्हणमाकनत्तयोः तमाह भगवान् आशु गुरुपुत्रः प्रतीयतान् योऽसौ इहत्वयाभ्यास्त्रस्तो बालको अवहतोऽग्निना समुद्र उवाच नैवाहर्षमहं देव दैत्यः पञ्चजनो महान् अन्तर्जलचरः कृष्ण शङ्खरूपधरोऽसुरः आस्ते तेनाहतो नूनं तच्छ्रुत्वा सत्वरं प्रभूजलमाविश्यतं गत्वा तापश्यतु दरेऽर्भकम् तदङ्गप्रभं शङ्खम् आदाय रथमागमद्य ततः संयमनीं नामायमस्य दयितां पुरीं गत्वा जनार्दनः शङ्खं प्रदद्दो सहलायुधः शङ्खनिर्घालमाकर्ण्य प्रजा संयमनो यमः तयोः सपर्यामहदीं चक्रे भक्त्युपबृंहिताम् वाचावनतः कृष्णं सर्वभूताश्रयालयम् लीलामनुष्य हे विष्णो अलिवयो करवाम किम् श्रीभगवानुवाच गुरुपुत्रमिहानीतं विषकर्मनिबन्धनम् अया आनयस्व महाराज मच्छासन पुरस्कृतः ततेति तेन उपानीतं गुरुपुत्रं यदुत्तमो दत्त्वा स्वगुरवे भूयः ऋणीष्वेति तमोचतुः गुरुवाच सम्यक् सम्पादितो वत्स भवद्भ्यां गुणनिष्क्रयः को निष्पद्विदगुरोः कामानाम् अवशिष्यते ये गच्छतं स्वगृहं वीरौ कीर्तिर्वामस्तु पावने छन्दांसि अयातयामानि भवन्त्विकपरद्रज गुरुणैवम् अनुज्ञातो रथेन अनिरङ्घसा आयातु स्वपुरं तात पर्जन्यनिनदे वै समनन्दन् प्रजा सर्वा दृष्ट्वा रामजनार्दनौ अपश्यन्त्यो बह्वहानि नष्टलब्धधनाय इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गुरुपुत्रानयनं नाम पञ्चचत्वारिंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।